Nityanandam, we request everyone to kindly be seated with your head, neck and spine in a straight line. Today, a few devotees are offering the Pratyaksha Pada Puja. All the puja participants and everybody else who's participating in this puja physically here and online to declare the following with integrity and authenticity. If you agree to the following statements, please say yes at the end of each declaration loudly. I authentically cognize, which is internally process, understand and declare the truth that cosmic energy exists. Yes. I authentically cognize, which is internally process, understand and declare the truth that Swamiji, Nityanandeshwara Sadashiva and Nityanandeshwari Adi Shakti, Guru Paduka and the Atmalinga are the Chinmaya Vigrahas, embodiment and representation of that very cosmic energy. Yes. I authentically cognize, which is internally process, understand and declare the truth that whatever I offer during the Pada Puja to Swamiji and the Sadashiva Puja to Nityanandeshwara Sadashiva and Nityanandeshwari Adi Shakti will reach the cosmic source of energy directly. Yes. I authentically cognize, which is internally process, understand and declare the truth of Soham Asmi, that even when I worship, I am Him. Yes. We will now enter into the Pratyaksha Pada Puja, followed by the Sadashiva Puja. Please be seated in a meditative space of gratitude and deep restful awareness in your Anandagandha. Sadguru Vandanam. Nityanandam Paramasukadam Kevalam Jnanamurtim Dvandvaditam Gagana Sadrisham Tattvamasyaadilaksham Ekam Nityam Vimalamachalam Sarvadi Sakshibhutam Bhavaditam Trigunarahitam Sadgurum Tam Namami. Guru Parampara Vandanam. Nityanandeshwara Sadashiva Samarambam Nityanandeshwari Adi Shakti Madhyamam Nityananda Paryantam Vande Guru Paramparam. Arunagiri Yogishwara Vandanam. Lalate Tripundri Nitilakೃತ Kasturi Tilakaha Spuran Maladhara Spurita Katikaupi Navasanaha Dadano Dushtaram Shirasi Panirajam Shashikalam Pradipa Sarvesham Arunagiri Yogi Vijayate. Tattva Chamanam.
ॐ आत्मतत्त्वं शोधयामि स्वधा ॐ विद्यातत्त्वं शोधयामि स्वधा ॐ शिवतत्त्वं शोधयामि स्वधा शुक्लांबरधरं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। प्राणायाम ओम ॐ ईशानमूर्धाय नमः। ओम ह्रीं तत्पुरुषवक्त्राय नमः। ओम हुं अघोरहृदयाय नमः। ओम ह्रीं वामदेवगुह्याय नमः। ओम हं सत्योजातमूर्तये नमः। ओम हां हृदयाय नमः। ओम ह्रीं शिरसे नमः। ओम हुं शिखायै नमः। ओम ह्रीं कवचाय नमः। ओम हं नेत्रेभ्यो नमः। ओम सहस्राय नमः। संकल्प मम पार्थ समस्त दुरितक्षय द्वारा श्री सद्गुरु प्रीत्यर्थं श्री नित्यानंदेश्वरी आदिशक्ति समेत श्री नित्यानंदेश्वर सदाशिव प्रीत्यर्थं शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे नित्ययुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये हेवलम्बनाम संवत्सरे दक्षिणायने सदाशिवोऽहमृतो कटकमासे शुक्लपक्षे तृतीयायां शुभतिथौ बुधवासरयुक्तायां पूर्वफल्गुनी नक्षत्रे वरियन्योग गरजकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ कनकबालगोत्रोद्भवस्य नित्यशिवप्रियन्नामधेयस्य मृगशिरा नक्षत्रे मिथुनरासो जातायाः राजेश्वरीनां याः मूला नक्षत्रे धनुर्रासो जातस्य वैष्णवानामधेयस्य रोहिणी नक्षत्रे ऋषभरासो जातायाः विघ्नेश्ववीरानामधेयस्य सकुटुम्बस्य क्लैरा लांग नाम याः डेविड लांग नामधेयस्य आस्टिन लांग नामधेयस्य सकुटुम्बस्य निचारिका मरिगोडर नाम याः सकुटुम्बस्य नागराज नामधेयस्य जयंती नाम याः वीरलक्ष्मी नाम याः आनंदिनी नाम याः अग्नि अभोजित नामधेयस्य सकुटुम्बस्य च श्री कैलासोन्नत द्वादशान्त श्यामला पीठारूढ़ श्री मीनाक्षी सुंदरेश्वरा भिन्न स्वरूप
परशिवपुत्र रत्नकुमार गुरुमन्यतुल्यावतार श्रीपार्वती स्तन्यपानलब्ध दिव्यज्ञानविश्रुत सकल निगमागमसारभूत द्राविड वेद प्रवर्तक श्रीमत् परमशिव करुणा समधिगत मुक्तामय चतुरश्रयान स्थापक शैव समय कर्त्रे सर्वज्ञ पीठारूढ़ श्री जगद्गुरो श्री ज्ञान संबंध देशिक स्वामिनाम अवतारभूत तत्पुनरुद्धृत सर्वज्ञ पीठारूढ़ तज्ञान साम्राज्य शासक तृणवद्युत्तर द्विशततम गुरु महासन्निधान महानिर्वाणि पीठस्य अष्टोत्तर सहस्र श्री महामंडलेश्वर श्रीमत् परमहंस परिव्राजकाचार्य वर्य सच्चिदानंद प्रणव स्वरूप श्रोत्रिय ब्रह्मनिष्ठा नित्योत्सव नित्य मंगल नित्य कल्याण नित्य रजित नित्यानंद ध्यान पीठ महासंस्थान महासिंहासन पीठ कर्त्रे जगद्गुरु भगवान श्रील श्री परमहंस नित्यानंद श्री ज्ञान संबंध देशिक परमाचार्य स्वामी भगवत्पादाचार्य प्रीत्यर्थम परमहंस नित्यानंद पादारविंदयोः भक्ति सिद्ध्यर्थम गुरुकृपा कटाक्ष सिद्ध्यर्थम क्षेमस्थैर्य वीर्य विजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम मम समस्त दुर्विदोपशान्त्यर्थम समस्त मंगल अवाप्त्यर्थम श्री सद्गुरु प्रसादेन सकुटुम्बस्य ज्ञान वैराग्य जीवन मुक्ति प्राप्त्यर्थम श्री सर्वदेव देवी स्वरूप सद्गुरु नित्यानंद देव प्रत्यक्ष पाद पूजां करिष्ये श्री नित्यानंदेश्वरी आदिशक्ति समेत श्री नित्यानंदेश्वर सदाशिव पूजां च करिष्ये। ओम उपस्पृश्य घंटानाद ओम आगमार्तन्तो देवानां गमनार्तन्तो राक्षसां घंटानादं करोम्यादो देवता वाहनलाञ्छनं घंटा देवताभ्यो नमो नमः। मानस पूजा ओम हृत्पद्ममासनं दद्यात् सहस्रारच्युतां हृदैः पाद्यं चरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत् तेन अमृतेन आचमनीयं स्नानीयं तेन च स्मृतम् आकाशतत्त्वं वस्त्रं स्यात् गन्धस्यात् गन्धतत्त्वकं चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्थं नैवेद्यं स्याच्युताम्बुधिः अनाहतध्वनिर्घण्टा वायुतत्त्वं च चामरं सहस्रारं भवेत् छत्रं शब्दतत्त्वं च गीतकं नृत्यमिन्द्रियकर्माणि चाञ्चल्यं मनसस्तथा सुमेखलां पद्ममालां पुष्पं नानाविधं तथा अमायाद्यैर्भावपुष्पैः अर्चयेद् भावगोचरम् अमायं मनहङ्कारम् अरागं ममदं तथा अमोहकं मदम्भं च अद्वेषाक्षोभकौ तथा अमात्सर्यं मलोभं च
दशपुष्पं विदुर्बुधाः अहिंसा परमं पुष्पं पुष्पमिन्द्रियनिग्रहः दया पुष्पं क्षमा पुष्पं ज्ञानपुष्पं च पञ्चमम् इति पञ्चदशैर्भावपुष्पैः सम्पूजयेत् सद्गुरुम्। उपचार पूजा। आसनम् ॐ सर्वभूतान्तरस्थाय सर्वभूतान्तरात्मने कल्पयाम्युपवेशार्थम् आसनं ते नमो नमः। ॐ ह्रीं इदं सुवर्णासनं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। स्वागतम् ॐ शान्तत्वात् सर्वकर्तृत्वात् भावोत्परतिकारणात् शिव उक्तो महातन्त्र मन्त्रविद्भिः सदा शिवः तस्मै शिवाय गुरवे वीतरागकलाय वै अमेयत्वात् अचत्वाचत् प्रकीर्तितः। ॐ यस्य दर्शनमिच्छन्ति देवाः स्वाभीष्टसिद्धये तस्मै ते परमेशान स्वागतं स्वागतं प्रभो। अद्य मे सफलं जन्म जीवनं सफला क्रियाः स्वागतं यत्त्वया तन्मे तपसान् फलमागतम्। ॐ ह्रीं सर्वदेवदेवी स्वरूप सद्गुरुनित्यानन्ददेव स्वागतं सुस्वागतं दे। पाद्यम् ॐ यद्भक्तिलेश संपर्कात् परमानंद संप्लवः तस्मै ते परमेशान पाद्यं शुद्धाय कल्पये। ॐ ह्रीं एतत्पाद्यं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। अर्घ्याः ॐ दूर्वाक्षरसमायुक्तं बिल्वपत्रं ददा परं शोभनं शङ्खपात्रस्थं गृहाणार्घ्यं महेश्वर। ॐ ह्रीं एषोऽर्घ्यः सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय स्वाहा। आचमनीयम् ॐ मन्दाकिन्यास्तु यद्वारी सर्वपापहरं शुभं ग्रहाणाचमनीयं त्वं मया भक्त्या निवेदितम्। ॐ ह्रीं इदम् आचमनीयोदकं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय स्वदा। मधुपर्कः ॐ
सर्वकल्मषनाशाय परिपूर्णसुधात्मकम् मधुपर्कमिमं देव कल्पयामि प्रसीद मे। ॐ ह्रीं एष मधुपर्कः सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय स्वदा। गन्धतैलम् ॐ स्नेहं गृहाण स्नेहेन लोकानामितकारक सर्वलोकेषु शुद्धस्त्वं ददामि स्नेहमुत्तमम्। ॐ ह्रीं इदं गन्धतैलं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय निवेदयामि। स्नानीयम् ॐ इदं सुशीतलं वारि स्वच्छं शुद्धं मनोहरं स्नानार्थं ते मया भक्त्या कल्पितं प्रतिगृह्यताम्। ॐ ह्रीं इदं स्नानियोदकं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय निवेदयामि। वस्त्रम् ॐ मायाचित्रपटाच्छन्न निजगुह्योरुतेजसे निरावरण विज्ञाय वासस्ते कल्पयाम्यहम्। ॐ ह्रीं इदं वस्तोत्तरीयं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय निवेदयामि। आभरणम् ॐ स्वभावसुन्दरान् गायनानाशक्त्याश्रयायते सुवर्णं भूषणं तुभ्यं कल्पयामि प्रसीद मे। ॐ ह्रीं इदं सुवर्णाभरणं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय निवेदयामि। गन्धः ॐ शरीरं तेन जानामि चेष्टां नैव च मया निवेदितान् गन्धान् प्रतिगृह्य विलिप्यताम्। ॐ ह्रीं एष गन्धः सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। पुष्पम् ॐ तुरीयवनसम्पन्नं नानागुणमनोहरम् आनन्दसौरभं पुष्पं गृह्यतामिदमुत्तमम्। ॐ ह्रीं एतानि सचन्दनपुष्पाणि सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय वौषटे।
बिल्वपत्रम् ॐ अमृतोद्भवं श्रीवृक्षं शङ्करस्य सदा प्रियं बिल्वपत्रं प्रयच्छामि पवित्रं ते सुरेश्वर ॐ ह्रीं एतानि सचन्दन बिल्वपत्राणि सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय वौषटे तुलसी पत्रम् ॐ नमस्ते बहुरूपाय वरदमूर्तये परमात्मने स्वाहा ॐ ह्रीं इदं सचन्दन तुलसी पत्रं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। धूपः ॐ वनस्पतिरसो दिव्यो गन्धाद्यः सुमनोहरः आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् ॐ ह्रीं एष धूपः सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। दीपः ॐ सुप्रकाशो महादीपः सर्वतस्तिमिरापः सभाख्याभ्यन्तरज्योतिर्दीपोऽयं प्रतिगृह्यताम् ॐ ह्रीं एष दीपः सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। नैवेद्यम् ॐ नैवेद्यं विविधं देव शर्करादिविनिर्मितं मया निवेदितं भक्त्या गृहाण परमेश्वर ॐ ह्रीं इदं शोभकर्णनैवेद्यं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय निवेदयामि। पानीयम् ॐ समस्तदेवदेवेश सर्वतृप्तिकरं वरम् अखण्डानन्दसम्पूर्णं गृहाण जलमुत्तमम् ॐ ह्रीं इदं पानार्तोदकं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। पुनराचमनीयम् ॐ उच्छिष्टमप्यशुचिर्वा यस्य स्मरणमात्रतः शुद्धिमाप्नोति तस्मै ते पुनराचमनीयकम् ॐ ह्रीं इदं पुनराचमनीयोदकं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय स्वाहा।
आरात्रिकम् ॐ ह्रीं एषा दीपमाला सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। ॐ राजाधिराजाय प्रदञ्जदायिने नमो वयं वैष्णवाय कुर्महे कामकामाय मह्यं कामेश्वरो वैष्णवनो ददातो कुबेराय वैष्णवनाय महाराजाय नमः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी दैवं नमामि भवानी दैवं नमामि भवं भवानी दैवं नमामि। पुष्पाञ्जलिः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। अनेकतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अनेकजन्मसम्प्राप्तकर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्री गुरवे नमः। मन्नादस्त्री जगन्नाथो मद्गुरु श्री जगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। पुष्पाञ्जलिं समर्पयामि सद्गुरुचरणकमलेभ्यो नमः। ॐ नित्यानन्दम्